कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः वसुदेवसुतं देवं गन्धचाडुरमर्दनं देवके परमानन्दं कृष्णं वन्दे जगद्गुरुं कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः नमोऽस्नन्त्वाय सहस्रमूर्ते सहस्रपादाशिशिरोरभावे सहस्रनामने पुरुषाय शास्वते सहस्रगोटे उवधारिणे नमः जय जय श्री राधा रमण, जय जय नमल किशोर जय गोपी चोर प्रभु जय जय माखन चोर जय जय चोर।, चोर।, चोर ओम नमः संभवाय च मयोभवाय च नमः शंकराय च मक च नमः शिवाय च शिवतराय च ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं वरशुमग्रहराभेति हस्तं प्रसन्नं पद्मासीनं समन्तातस्तु तुर्मरणगरेण व्याघकीर्तिं वजानं विश्ववाद्यं विश्ववन्द्यं निखलभयहरं पञ्चवक्त्रं त्रिनेत्रम् कर की गायज करवणन जम मजंवा परारदिहत शर्वेता छमस्वा जय जय करुणाधे श्री महादेव शंभु हर हर करुणाधि श्री महादेव शंभु ज्या कुंदेन्दु तुषार धवला जा शुभ्रवस्त्राविता जा वीडावरदण्डमण्डितकरा जातपद्मासना या ब्रह्माच्युतशङ्करावहृतभिहृदे वयी सदा वन्दिता सा मां पातु सरस्वती भगवति निःसे स व्यासाय विष्णुरूपाय विष्णुरूपाय व्यासिणे ॐ हरि ओं नमो ब्रह्मणदेवाय हिताय च जगतिताय कृष्णाय गोविन्दाय नमो नमः गुरूर ब्रह्मा गुरूर विष्णु गुरूर्विष्णु देवो महेश्वरः गुरुर् साक्षात् परब्रह्म तस्मै श्री गुरवे नमः ध्यानमूलं गुरुर्मूर्ते पूजामूलं गुरुर्पदम् मन्त्रमूलं गुरुर्वाक्यम् मोक्षमोलं गुरु कृपा देवाधीनं जगत सर्वं मन्त्राधीना च देवता ते दे मन्त्रा ब्राह्मणादीने तस्माद् ब्राह्मण देवता समेहितार्थार्पणकामधेनवः अपार संसार तव पुनन्तु मां ब्राह्मणपादपांसः गुरुरुचनकमलेभ्यो नमः व्यासाय नमः विष्णुरूपाय नमः प्रार्थनापूर्वकं नमस्करोमि पूजनं समर्पयामि हेलो <laughs> यो मेदगुंग हवि प्रजाना नामे अर्थोदशा वेरागुंग सर्वगण गुंग सोस्ताए आत्मशनी प्रजाशनी पशुशनी लोकाभाय वयसनी अग्नि प्रजा बहुराम्मे करोत्व पयोरे तो कदली गर्भसंभूत गर्पूरम तो प्रदीपतम आरारतिम गु पश्यम वरदो भव ओं जय शिव कारा भोले भ they